मध्यम माधवन्यं समर्पयामः दोहं मात्रामयां सदांगं गुप्पुरं दोहं सुमन्दिं सुमनोहरं व्याहरणं युक्तं दोहोपजं मदीकृतदानहाम् ॐ एकदीपोपजातं निर्वयामहाम् कर्पूरनिराञ्जनदीपोपजातं निर्वहेर्याय पार्वतीनाय नमो नमः ॐ नमो महासर्वनवाय नमः ॐ सां सों षण्मुखाय नमः ॐ कुमाराय नमः ॐ विशाखाय नमः ॐ वल्लीकान्ताय नमः ॐ उच्चुडम्बाय नमः ॐ प्रतिडम्बाय नमः ॐ सर्वस्वामिने नमो नमः प्रार्थना पुष्पाणिं समर्पयामः मध्य पूर्वेवं ग्रहगुणविशेषेण वसिष्ठादयामस्यां वर्तमान्याः सुमनक्षत्राणां सीनित्यं नामदेस्यानां सेमातुज्यर्थं सल्लय्य सुमनक्षत्राणां सल्लय्या नामदेस्यानां सेमातुज्यर्थं रत्नसिंहं सुमनक्षत्राणां रत्नसिंहं नामदेस्यानां सेमातुज्यर्थं सदाशिवं पिळ्ळै सुमनक्षत्राणां सदाशिवं पिळ्ळै नामदेस्यानां सेमातुज्यर्थं कनहम्म सुमनक्षत्राणां कनकम्मा नामदेस्यानां सेमातुज्यर्थं सरवणन् सुमनक्षत्राणां सरवणन् नामदेस्यानां सेमातुज्यर्थं विवेकानन्दराजा सुमनक्षत्राणां विवेकानन्दराजा नामदेस्यानां सेमातुज्यर्थं सुरेश्वरन् सुमनक्षत्राणां सुरेश्वरन् नामदेस्यानां सेमातुज्यर्थं मयूरदी सुमनक्षत्राणां मयूरदी नामदेस्यानां सेमातुज्यर्थं आदिश सुमनक्षत्राणाम् आदिश नामदेस्यानां सेमातुज्यर्थं अक्षरा सुमनक्षत्राणाम् अक्षरा नामदेस्यानां सेमातुज्यर्थं अवनिश सुमनक्षत्राणाम् अवनिश नामदेस्यानां सेमातुज्यर्थं सेन्दूरन् सुमनक्षत्राणां सेन्दूरन् नामदेस्यानां सेमातुज्यर्थं सिन्धुजा सुमनक्षत्राणां सिन्धुजा नामदेस्यानां सेमातुज्यर्थं शिवायन् सुमनक्षत्राणां शिवायन् नामदेस्यानां सेमातुज्यर्थं ओमेश सुमनक्षत्राणाम् ओमेश नामदेस्यानां सेमातुज्यर्थं सेन्दन् सुमनक्षत्राणां सेन्दन् नामदेस्यानां सेमातुज्यर्थं यालेष्णलता सुमनक्षत्राणां यालेष्णलता नामदेस्यानां सेमातुज्यर्थं तनुजा सुमनक्षत्राणां तनुजा नामदेस्यानां सेमातुज्यर्थं चन्द्रकुमार सुमनक्षत्राणां चन्द्रकुमार नामदेस्यानां सेमातुज्यर्थं नन्दकुमार सुमनक्षत्राणां नन्दकुमार नामदेस्यानां सेमातुज्यर्थं श्यामला सुमनक्षत्राणां श्यामला नामदेस्यानां सेमातुज्यर्थं क्षेत्रण्या सुमनक्षत्राणां क्षेत्रण्या नामदेस्यानां सेमातुज्यर्थं प्रणव सुमनक्षत्राणां प्रणव नामदेस्यानां सेमातुज्यर्थं शोभश्री सुमनक्षत्राणां शोभश्री नामदेस्यानां सेमातुज्यर्थं शिवानन्दराज सुमनक्षत्राणां शिवानन्दराज नामदेस्यानां सेमातुज्यर्थं जयानन्दराज सुमनक्षत्राणां जयानन्दराज नामदेस्यानां सेमातुज्यर्थं सदानन्दराज सुमनक्षत्राणां सदानन्दराज नामदेस्यानां सेमातुज्यर्थं प्रार्थना पुष्पाणिं समर्पयामः नमो नमः नानाविधानि वरफलपुष्पाणि समर्पयामः ॐ वन्दे राजा वरुणो वन्दे राजलक्ष्मणिः वन्देन्द्रास्तद्वेष्टदारयदां ध्रुवं कर्पूरनिराञ्जनं मृगयामिम्